इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका मुदिता वेतालः प्रधानमन्त्री नरेन्द्र मोदी अद्य एकविंशतिः व्याख्याः समन्विताः श्रीमद्भगवद्गीतायाः एकादश खण्डानां लोकार्पणं करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य श्रव्यांकन माध्यमेन भारत बांग्लादेशयोः मध्ये मैत्री सेतोः उद्घाटनं करिष्यति। संसदः सामान्य कार्यावधिः अद्यारभ्य प्रातः एकादशवादनात् सायं षड्वादनं यावत् भविष्यति। अपि च यूरोप यात्रायां चतुर्थान्तिम स्पर्धायां भारतीय हॉकी दलेन गतदिने बेल्जियम देशस्य एंटवर्प नगरे ब्रिटेन दलं 3-2 अंकांतरालेन पराजितम्। प्रिय श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्य भावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। इदानीं वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य एकविंशतिः व्याख्याः समन्विताः श्रीमद्भगवद्गीतायाः एकादश खण्डानां लोकार्पणं करिष्यति। लोकार्पण कार्यक्रमोऽयं लोककल्याण मार्गे भविष्यति। अत्रावसरे जम्मू कश्मीरस्य राज्यपालः मनोज सिन्हा अथ च डॉ करण सिंहः उपस्थास्यतः। अस्माकं वार्ताहरेण सूचितं यत् प्रथमोऽयं अवसरः यदा विविध वाख्या समन्विता श्रीमद्भगवद्गीता प्राकाश्यम् आगता। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य श्रव्यांकन माध्यमेन भारत बांग्लादेशयोः मध्ये मैत्री सेतोः उद्घाटनं करिष्यति। अत्रावसरे प्रधानमन्त्री त्रिपुरायां नैकासाम् आधारिक परियोजनानां आधारशिलाः अपि स्थापयिष्यति। अयं मैत्री सेतुः सेतुवेनी नद्यां निर्मितोऽस्ति। इयं हि त्रिपुरा राज्यस्य बांग्लादेशे च भारतीय सीमायाः मध्ये प्रवहति। प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् सम्प्रति भारतं स्वतन्त्रतायाः हीरक जयन्ती वर्षम् अनुपालयति। एषमः स्वतन्त्रता दिवसः तादृशः भवेत् यत् हुतिंगतानां वीरभटानां स्वतन्त्रता सेनानीनां च भावनाः अन्तर्निहिता स्यात्। श्रीमोदी स्वतन्त्रता दिवस आयोजनाय संरचितायाः राष्ट्रिय समित्याः अन्तर्जालिकम् उपवेशनं सम्बोधयति स्म। संसदः सामान्य कार्यावधिः अद्यारभ्य प्रातः एकादशवादनात् सायं षड्वादनं यावत् भविष्यति। गतदिने 20 दलानां प्रतिनिधीनाम् उपवेशने संसदः कार्यसमित्या निर्णयोऽयं स्वीकृतः। सदनद्वयस्य सदस्याः निर्धारितस्थलेषु उपविश्य कार्यं करिष्यन्ति। अवधेयमस्ति यत् कोविड संक्रमणं निध्याय अयं निर्णयः स्वीकृतः। केन्द्रीय वित्त राज्य मन्त्रिणा अनुराग ठाकुरेण स्पष्टीकृतं यत् प्रशासनेन सार्वजनिक क्षेत्राणां बैंकेभ्यः कापि समानोत्तर दायित्व संहिता नैव निर्मीयते। लोकसभायां गतदिने लिखितोत्तरे अमुनेदं प्रोदीरितम्। सममेव प्रोक्तं यत् बैंकानां कार्याचरणं 5 दिनानि यावत् कर्तुमपि समित्याः कोऽपि प्रस्तावः नैव विद्यते। यूरोप यात्रायां चतुर्थान्तिम स्पर्धायां भारतीय हॉकी दलेन गतदिने बेल्जियम देशस्य एंटवर्प नगरे ब्रिटेन दलं 3-2 अंकांतरालेन पराजितम् इति वार्ताः।